ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಶ್ರಾವಣ ಮಾಸದ ರವಿವಾರದ ಈ ದಿನ ನಾವು ಶ್ರೀ ರವಿಸ್ತುತಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಮಂತ್ರದ ಈ ಸಾಲುಗಳನ್ನು ಬ್ರಹ್ಮದೇವರೇ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸಮಸ್ತ ಪಾಪರಾಶಿಗಳು ತಕ್ಷಣ ನಾಶವಾಗುತ್ತವೆ. ಸಹಸ್ರಪಟ್ಟು ಅಧಿಕ ಪುಣ್ಯಫಲ ಲಭಿಸುತ್ತದೆ. ಜ್ಞಾನದ ಪ್ರಕಾಶ ಜೀವನದಲ್ಲಿ ಆಗಮಿಸುತ್ತದೆ. ಆರೋಗ್ಯ ಸಂರಕ್ಷಣೆಯಾಗುತ್ತದೆ ಮತ್ತು ಕೀರ್ತಿ ಲಭಿಸುತ್ತದೆ. ಈ ಮಂತ್ರವನ್ನು ನೀವೇ ಪಾರಾಯಣ ಮಾಡಿದರೆ ಉತ್ತಮ. ಕಾರಣಾಂತರಗಳಿಂದ ಮಂತ್ರ ಪಾರಾಯಣ ಮಾಡಲು ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಈ ಮಂತ್ರವನ್ನು ಶ್ರವಣ ಮಾಡಿ ಬಂಧುಗಳೇ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಸುಟ್ಟ ಗಾಯದ ಕಲೆಗಳನ್ನು ಹೋಗಲಾಡಿಸಲು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ನೇರಳೆ ಮರದ ಎಲೆಗಳನ್ನು ಚೆನ್ನಾಗಿ ತೊಳೆದು ಅವುಗಳನ್ನು ಜಜ್ಜಿ ಅವುಗಳ ಪೇಸ್ಟನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ. ಈ ಪೇಸ್ಟನ್ನು ಕಲೆಯಿರುವ ಜಾಗಕ್ಕೆ ಪ್ರತಿದಿನ ಹಚ್ಚಿ. ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಕಲೆಗಳು ಕ್ರಮೇಣ ಮಾಯವಾಗುತ್ತವೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ "ನಮೋ ರವಿದೇವ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ನಮಸ್ತೆ ದೇವದೇವೇಶ ಸಹಸ್ರಕಿರಣೋಜ್ವಲ ಲೋಕದೀಪ, ನಮಸ್ತೇಸ್ತು ನಮಸ್ತೆ ಕೋಣವಲ್ಲಭ. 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 ನಮಸ್ತೆ ದೇವದೇವೇಶ ಸಹಸ್ರಕಿರಣೋಜ್ವಲ. लोकदीपा नमस्तेऽस्तु नमस्ते कोणवल्लभा। नमस्ते देवदेवेशा सहस्राकिरणोज्ज्वला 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 लोकदीपा नमस्तेऽस्तु नमस्ते कोणवल्लभा। नमस्ते देवदेवेशा सहस्रकिरणोज्ज्वला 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 लोकदीपा नमस्तेऽस्तु नमस्ते कोणवल्लभा। नमस्ते देवदेवेशा सहस्रकिरणोज्ज्वला। लोकदीपा नमस्तेऽस्तु नमस्ते कोणवल्लभा। नमस्ते देवदेवेशा सहस्राकिरणोज्ज्वला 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 लोकदीपा नमस्तेऽस्तु नमस्ते कोणवल्लभा। नमस्ते देवदेवेशा सहस्रकिरणोज्ज्वला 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 लोकदीपा नमस्तेऽस्तु नमस्ते कोणवल्लभा। नमस्ते देवदेवेशा सहस्रकिरणोज्ज्वला। लोकदीपा नमस्तेऽस्तु नमस्ते कोणवल्लभा।